दशकं 13 हिरण्याक्षवधः। हिरण्याक्षं तावत् वरदभवदन्वेषणपरं चरन्तं सांवर्ते पयसि निजजङ्घापरिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारदमुनिः शनैरुचे नन्दन् दनुजमपि निन्दंस्तव बलम् स मायावी विष्णोर्हरति भवदीयां वसुमतीं प्रभो कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासौ क्वासा इति स मुनिना दर्शितपतः भवन्तं सम्प्राप धरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विध्यन्तं दितिसुतमवज्ञाय भगवन् महीं दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयुङ्क्ता मृधविधौ गदापाणौ दैत्ये त्वमपि हि गृहीतोन्नतगदो नियुद्धेन क्रीडन् घटघटरवोद्गुष्टवियता रणालोकौत्सुक्यात् मिलति सुरसङ्घे द्रुतममं निरुन्ध्यासन्ध्यातः प्रथममिति धात्रा जगदीशे गदोन्मर्दे तस्मिन् तव खलु गदायां दितिभुवो गदाघातात् भूमौ झटिति पतितायामहह भोः मृदुस्मेरास्यस्त्वं धनुजकुलनिर्मूलनचणं महाचक्रं स्मृत्वा करभुवि दधानो रुरुचिषे ततः शूलं कालप्रतिमरुषि दैत्येन् विसृजति त्वयि चिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु वितुदं त्वां समतनोत् गलन्माये मायाः त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कणलवनिपातेन विधुते ततो मायाचक्रे विततघनरोषान्धमनसं गरिष्ठाभिमुष्टिप्रहृतिभिरभिघ्नन्तमसुरं कराघ्रेण स्वेन श्रवणपदमूले निरवधिः महाकायस्सोऽयं तव करसरोजप्रमथितो गलद्रक्तो वक्त्रात् अपतदृशभिश्लाघितहतिः तदा त्वामुद्धाम प्रमदभरविद्योतिहृदयाः मुनीन्द्रासान्द्राभिः स्तुतिभिरनुवन्नध्वरतनुम् त्वचिच्छन्दो रोमस्वपि कुशगणचक्षुषि घृतं चतुर्होतारोङ्घ्रौ सृगपि वदनी चोदरयिडा ग्रहा जिह्वायां ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यं वरदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्णं सम्प्राप्तः सुकरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायणाखिल गुरु भगवन् नमस्ते।